ॐ गणानां त्वा गणपतिगुं हवामहे कविं कवीनामुपमस्रवस्तमं ज्येष्ठराजं ब्रह्मणस्पद आनशृण्वन्नोतिभिस्सीदसाधनम् ॐ श्रीमहागणाधिपतये नमः चञ्च मे मयश्च मे प्रियञ्च मेऽनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे धृतिश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे सीरञ्च मे लयश्च मृतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातश्च मे दीर्घायुत्वञ्च मे नमित्तञ्च मे भयं च मे सुगं च मे शयनं च मे शूषा च मे सुदिनं च मे ॐ शान्तिः शान्तिः शान्तिः। ॐ नमो भगवते रुद्राय ॐ नमस्ते रुद्रमन्यव उतो तैषवे नमः नमस्ते अस्तु धन्वने बाहुभ्यामुत ते नमः या तैषः शिवतमा शिवं बभूवते धनुः शिवा शरव्या या तव तया नो रुद्रमृडया या ते रुद्रशिवा तनूरघोरा पापकाशिनी तया नस्तनुवासन्तमया गिरिशन्ताभिषाकशीः यामिषुं गिरिशन्तहस्ते बिभर्ष्यस्तवे शिवाङ्गिरित्रतां कुरु माहिगुंसे पुरुषं जगतो शिवेन वचसा त्वा गिरिशाच्छा वदामसि यदा नः सर्वमिज्जगदयक्ष्मगुं सुमना असतो अध्यवोचदधिवक्ता प्रथमो दैव्योऽभिषको अहीगुश्च सर्वाञ्जम्भयन् सर्वाश्च यातु धान्यः असौ यस्ताम्रो अरुणवुत बभ्रुः सुमङ्गलः ये चेमागुं रुद्रा अभितो दिक्षुश्रिताः सहस्रशो वैशागुं हेडयीमहे असव्यो वसत्पतिनीलग्रीवो विलोहितः उतैनं गोपा अदृशन्नदृशन्नुदहार्यः उतैनं विश्वा भूतानि सदृष्टो मृडयातिनः नमो अस्तु नीलग्रीवाय सहस्राक्षाय मीढुषे अथो ये अस्य सत्त्वानो हन्तेभ्यो करन्नमः प्रमुञ्च धन्वनस्त्वमुभयोरात्मयोज्यां याश्च ते हस्तैषवः पराता भगवो वपाम् अवतत्यधनुस्त्वगुं सहस्राक्षशतेषु धे निशीर्यशिल्याणां मुखा शिवो नः सुमना भव विज्यं धनुःकपद्धिनो विशल्यो बाणवागुम् उत अनेसन्नस्येषव आभुरस्य निसङ्गतिः याते हेतिर्मीडुष्टमहस्ते बभूवते धनुः तयास्मान् विश्वतस्त्वमयक्ष्मया परिभुजा नमस्ते अस्त्वायुधाय नातताय धृष्णवे उभाभ्यामुतते नमो बाहुभ्यां तव धन्वने परिते धन्वनो हेतिरस्मान् वृणक्तु विश्वतः अथो यशुस्तवारे अस्मन्निदेहितं शम्भवे नमः नमस्ते अस्तु भगवन् विश्वेश्वराय महादेवाय त्र्यम्बकाय त्रिपुरान्तकाय त्रिकाग्निकालाय कालाग्निरुद्राय नीलकण्ठाय मृत्युञ्जयाय सर्वेश्वराय सदाशिवाय श्रीमन्महादेवाय नमः नमो हिरण्यवाहवे सेनान्ये दिशाञ्च पतये नमो नमो वृक्षेभ्यो हरिकेशेभ्यः पशूनां पतये नमो नमः सस्पिञ्जराय त्विषीमते पथीनां पतये नमो नमो बब्लुसाय विव्याधिनेन्नानां पतये नमो नमो हरिकेशायोपवीतिने पुष्टानां पतये नमो नमो भवस्य हेत्यै जगतां पतये नमो नमो रुद्राय तताविने क्षेत्राणां पतये नमो नमः सूताय हन्त्याय वनानां पतये नमो नमो रोहितायष्ठपतये वृक्षाणां पतये नमो नमो मन्त्रिणे वाणिजाय कक्षाणां पतये नमो नमो भुवन्तये वारिवस्कृतायौषधीनां पतये नमो नम उच्छैर्घोषाय क्रन्धयते पत्तीनां पतये नमो नमः कृष्णवीताय धावते सत्त्वनां पतये नमः नमः सहमानाय निव्याधिन आव्याधिनीनां पतये नमो नमः ककुभाय निषङ्गिने एष्टेनानां पतये नमो नमो निषङ्घिन इषुधिमते तस्कराणां पतये नमो नमो वञ्चते परिवञ्चते स्तायूणां पतये नमो नमो निचेरवे परिचरायारण्याणां पतये नमो नमः श्रुकाविभ्यो जिगाघुं सद्भ्यो मुष्णतां पतये नमो
नमोऽस्ति मध्यो नक्तञ्चरभ्यप्रकुन्तानां पतये नमो नम उष्णीशिने गिरिचराय कुलुञ्चानां पतये नमो नम इषुमध्यो धन्वाभिभ्यश्च वो नमो नम आतन्वानेभ्यः प्रतिदधानेभ्यश्च वो नमो नम आयश्चद्यो विषयद्भ्यश्च वो नमो नमोऽस्यद्यो विद्यद्भ्यश्च वो नमो नम आसीनेभ्यश्च यानेभ्यश्च वो नमो नमः स्वपद्यो जाग्रद्भ्यश्च वो नमो नमस्तिष्ठद्भ्यो दावद्भ्यश्च वो नमो नमः सवाभ्यः सवापतिभ्यश्च वो नमो नमो अश्वेभ्यो स्वपतिभ्यश्च वो नमः नम आव्याधिनीभ्यो विविध्यन्तेभ्यश्च वो नमो नम उगणाभ्यस्त्रिगुंहतेभ्यश्च वो नमो नमो गुस्सेभ्यो गुस्सपतिभ्यश्च वो नमो नमो व्रातेभ्यो व्रातपतिभ्यश्च वो नमो नमो घनेभ्यो घनपतिभ्यश्च वो नमो नमो विरूपेभ्यो विश्वरूपेभ्यश्च वो नमो नमो महद्भ्यः क्षुल्लकेभ्यश्च वो नमो नमो रथेभ्यो रथेभ्यश्च वो नमो नमो रथेभ्यो रथपतिभ्यश्च वो नमो नमः सेनाभ्यः सेनानिभ्यश्च वो नमो नमः क्षत्रुभ्यः सङ्गृहीतृभ्यश्च वो नमो नमस्तक्षभ्यो रथकारेभ्यश्च वो नमो नमः कुलालेभ्यः कर्मारेभ्यश्च वो नमो नमः पुञ्जिष्टेभ्यो निषादेभ्यश्च वो नमो नम इषुकृद्यो धन्वकृद्भ्यश्च वो नमो नमो मृगयुभ्यस्वनिभ्यश्च वो नमो नमः स्वभ्यस्वपतिभ्यश्च वो नमः नमो भवाय च रुद्राय च नमः सर्वाय च पशुपतये च नमो नीलग्रीवाय च शितिकण्ठाय च नमः कपड्डिने च युक्तकेशाय च नमः सहस्राक्षाय च शतधन्वने च नमो गिरिशाय च शिपिविष्ठाय च नमो मीडुष्टमाय चेषुमते च नमो रस्वाय च वामनाय च नमो बृहते च वर्षीयसे च नमो वृद्धाय च संवृद्ध्वने च नमो अग्र्याय च प्रथमाय च नम आशवे साजिराय च नमः शेघ्र्याय च शेभ्याय च नम ऊर्म्याय च वस्वन्याय च नमः स्रोतस्याय च द्वीप्याय च नमो ज्येष्ठाय च कनिष्ठाय च नमः पूर्वजाय च परजाय च नमो मध्यमाय चापगल्भाय च नमो जगन्याय च बुद्ध्याय च नमः सौभ्याय च प्रतिसर्याय च नमो याम्याय च क्षेम्याय च नम उर्वर्याय च खल्याय च नमः श्लोक्याय च वसान्याय च नमो वन्याय च कक्ष्याय च नमः श्रवाय च प्रतिश्रवाय च नमः आशुसेनाय च सुरथाय च नमः सूराय च वभिन्दते च नमो वर्मिने च वरूधिने च नमो बिल्मिने च कवचिने च नमः श्रुताय च श्रुतसेनाय च नमो दुन्दुभ्याय च हनन्याय च नमो दृष्णवे च प्रमृषाय च नमो दूताय च प्रहिताय च नमो निषङ्गिने शेषुधिमते च नमस्तीक्ष्णे शवे च युधिने च नमः स्वायुधाय च सुधन्वने च नमः श्रुत्याय च पथ्याय च नमः काट्याय च नीप्याय च नमः सोऽध्याय च सरस्याय च नमो नाध्याय च वैशन्ताय च नमः कूप्याय च वट्याय च नमो वर्ष्याय च वर्ष्याय च नमो मेघ्याय च विद्युत्याय च नमः ईद्रियाय च तप्याय च नमो वात्याय च रेश्मियाय च नमो वास्तव्याय च वास्तुपाय च नमः सोमाय च रुद्राय च नमस्ताम्राय च अरुणाय च नमः संगाय च पशुपतये च नमः उग्राय च भीमाय च नमो अग्रे वधाय च धूरे वधाय च नमो हन्त्रे च हनीयसे च नमो वृक्षेभ्यो हरिकेशेभ्यो नमस्ताराय नमः शम्भवे च मयो भवे च नमः शङ्कराय च मयस्कराय च नमः शिवाय च शिवतराय च नमस्तेऽध्याय च खूल्याय च नमः पार्याय च वार्याय च नमः प्रतरणाय चोत्तरणाय च नमः आतार्याय च लाध्याय च नमः शस्प्याय च फेन्याय च नमः सिकत्याय च प्रवाह्याय च नमः इरिण्याय च प्रपथ्याय च नमः किगुंशिलाय च क्षयनाय च नमः कपड्डिने च पुलस्तये च नमो गोष्ठ्याय च गृह्याय च नमस्तल्प्याय च गेह्याय च नमः काट्याय च गह्वरेष्ठाय च
नमो हृदयाय च निवेष्ट्याय च नमः पागुंसव्याय च रजस्याय च नमः शुष्क्याय च हरित्याय च नमो लोप्याय चोलप्याय च नम ऊर्व्याय च सोर्म्याय च नमः पर्ण्याय च पर्णसिद्ध्याय च नमोपगुरमाणाय च विघ्नते च नम आखिदते च प्रखिदते च नमो वक्किरिकेभ्यो देवानागुं हृदयेभ्यो नमो विक्षीणकेभ्यो नमो विचिन्वत्केभ्यो नम आनिर्हतेभ्यो नम आमीवत्केभ्यः द्रापे अन्धसस्पते दरिद्रन्नीललोहितां येषां पुरुषाणामेषां पशूनां माभिर्मा रोमो येषां किञ्चनाममतो या ते रुद्रशिवातनोः शिवा विश्वाह भेषजीं शिवा रुद्रस्य भेषजीतयानो मृडजीवसे इमागुं रुद्राय तवसे कपद्धिने क्षयद्वीराय प्रबरामहे मतिं यदा नस्यमसद्विपदे चतुष्पदे विश्वं पुष्टं ग्रामे अस्मिन्ननातुरम् मृडानो रुद्रोतनो मयस्कृतिक्षयद्वीराय नमसा विधेमते यच्चञ्चयोश्च मनुराय जय पिता तदस्यामतव रुद्रप्रणीतौ मानो महान्तमुतमानो अर्भकं मानवुक्षन्तमुतमानवुक्षितं मानो वधे पितरं मोतमातरं प्रिया मानस्तनुवो रुद्ररीरिषः मानस्तोके तनये मान आयुषि मानो गोषु मानो अश्वेषु रीरिषः वीरान्मानोर्द्रभामितो बधिर्हविष्मन्तो नमसा विधेमते आरात्ये घोघ्नपतपूरुषग्ने क्षयद्वीराय सुम्नमस्मेते अस्तु रक्षा च नो अधिसदेव ब्रूह्यदा च नः शर्म यच्छद्विबरः स्तुहि श्रुतं गत्तसदैयुवानं मृगन्न भीममपहन्तु मुग्रं मृडाचरित्रे रुद्रस्तवानो अन्यन्ते अस्मन्निव पन्तु सेनाः परिनो रुद्रस्य हेतिर्वृणक्तु परित्वेषस्य दुर्मतिरघायोः अवस्थिरामगवद्यस्तनुष्वमीड्वस्तोकाय तनयाय मृडयां मीडुष्टमशिवतमशिवो नः सुमना भवां परमे वृक्ष आयुधन्निधाय कृत्यं वसान आचर पिनाकं बिभ्रदागहीं विकृतविलोहित नमस्ते अस्तु भगवः यास्ते सहस्रगुं हेतयोन्यमस्मन्निवपन्तु ताः सहस्राणि सहस्रधा बाहुवोस्तव हेतयः तासामीशानो भगवः पराचीनामुखाकृधिं सहस्राणि सहस्रशो ये रुद्रा अधिभूम्यां तेषागुं सहस्रयोजने वदन्वानि तन्मसीम् अस्मिन् महत्यर्णवेऽन्तरिक्षे भवा अधिं नीलग्रीवासिति कण्ठाः सर्वा अधः क्षमाचराः नीलग्रीवासिति कण्ठादिवगुं रुद्रा उपस्थिताः ये वृक्षेषु सस्मिञ्जरा नीलग्रीवा विलोहिताः ये भूतानामधिपतयो विशिखासक्कबद्धिनः ये अन्नेषु विविध्यन्ति पात्रेषु पिबतो जनानो ये पथां पतिरक्षय ऐलमृदा यौयुतः ये तीर्थानि प्रचरन्ति शुकावन्तो निषङ्गिणः ययेतावन्तश्च भूयागुंसश्च दिशो रुद्रावितस्थिरे तेषागुं सहस्रयोजने वदन्वानि तन्मसीं नमो रुद्रेभ्यो ये पृथिव्या येऽन्तरिक्षे ये दिवि येषामन्नं वातो वरुषमिषवस्तेभ्यो दश प्रासेद्दश दक्षिणा दश प्रतीशिर्दशोदीशि दशोर्ध्वास्तेभ्यो नमस्ते नो मृडयन्तु तेयं जिस्मो यच्च नो द्वेष्टि तं भोजम्भे ददामि त्र्यम्बकयजामहे सुगन्धिं पुष्टिवर्धनम् उर्वारुकमिव बन्धना मृत्योर्मुक्षीयमामृता आतु यो रुद्रौ अग्नौ यो अप्सु यवोषधीषु यो रुद्रो विश्वा भुवना विवेश तस्मै रुद्राय नमो अस्तु तमुष्टु हि यस्विषुधन्वायो विश्वस्य क्षयति भेषजस्यां यक्ष्वा आमहेशौ मनसाय रुद्रन्नमो ओभिर्देवमस्रन्तु वस्याम् अयं मे हस्तो भगवान् अयं मे भगवत्तरः अयं मे विश्वभे एष जोयगुं शिवाभिवर्चनः एते सहस्रमयुतं पाशा मृत्यो मर्त्याय हन्तवे तान् यज्ञस्य मायया सर्वाणवयजामहे मृत्यवे स्वाहा मृत्यवे स्वाहा प्राणानां ग्रन्थिरसिरुद्रो मा विशान्तकः तेनान्नेनाप्यायस्व नमो रुद्राय विष्णवे मृत्युर्मे पाहि सदा शिवोम् ॐ शान्तिः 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 ॐ अग्ना विष्णो सजोषसेमा वर्धन्तु वाङ्गिरः जुम्नैर्वाजेभिरागतं वाजश्च मे प्रसवश्च मे प्रयतिश्च मे प्रसितिश्च मे धीतिश्च मे कृतश्च मे सुरश्च मे श्लोकश्च मे
श्रावश्च मे सुतिश्च मे ज्योतिश्च मे सुवश्च मे प्राणश्च मे पाणश्च मे व्यानश्च मे सुश्च मे चित्तञ्च म आधीतञ्च मे वाक्च मे मनश्च मे चक्षुश्च मे श्रोत्रञ्च मे दक्षश्च मे बलञ्च म ओजश्च मे सहश्च म आयुश्च मे जला च म आत्मा च मे तनोश्च मे शर्म च मे वर्म च मेऽङ्गानि च मे स्थानि च मे पुरोगुंसि च मे शरीराणि च मे ज्यैष्ठ्यञ्च म आधिपत्यञ्च मे मन्युश्च मे भामश्च मे मश्च मे भश्च मे जयमा च मे महिमा च मे प्रतिमा वरिमा च मे प्रतिमा च मे वर्ष्मा च मे द्राव्या च मे वृद्धञ्च मे वृद्धिश्च मे सत्यञ्च मे श्रद्धा च मे जगश्च मे धनञ्च मे वशश्च मे तृषश्च मे क्रीडा च मे मोदश्च मे जातञ्च मे जनिष्यमाणं च मे सूक्तञ्च मे सुकृतञ्च मे वित्तञ्च मे वेद्यञ्च मे भूतञ्च मे भोषश्च मे सुखञ्च मे सुपथञ्च म रुद्धञ्च म रुद्धिश्च मे क्लुप्तञ्च मे क्लुप्तिश्च मे मतिश्च मे सुमतिश्च मे चञ्च मे मयश्च मे प्रियञ्च मे अनुकामश्च मे कामश्च मे सौमनसश्च मे भद्रञ्च मे श्रेयश्च मे वस्यश्च मे यशश्च मे भगश्च मे द्रविणं च मे यन्ता च मे धत्ता च मे क्षेमश्च मे दुतश्च मे विश्वञ्च मे महश्च मे संविच्च मे ज्ञातञ्च मे सोश्च मे प्रसोश्च मे क्षीरञ्च मे लयश्च व्रतञ्च मे मृतञ्च मे यक्ष्मञ्च मे नामयश्च मे जीवातश्च मे दीर्घायुत्वञ्च मे नमित्रञ्च मे भयं च मे सुखं च मे शयनं च मे शूषा च मे सुदिनं च मे ऊर्क्ष मे सूनृता च मे पयश्च मे रसश्च मे घृतञ्च मे मधु च मे सग्धिश्च मे सपीतिश्च मे कृषिश्च मे वृष्टिश्च मे जैत्रञ्च मे औद्भिद्यञ्च मे रयश्च मे रायश्च मे पुष्टञ्च मे पुष्टिश्च मे विभु च मे प्रभु च मे भौ च मे भूयश्च मे पूर्णञ्च मे पूर्णतरञ्च मे कुतुश्च मे कूयवाश्च मे अन्नञ्च मे क्षुच मे व्रीहयश्च मे यवाश्च मे मासाश्च मे तिलाश्च मे मुद्गाश्च मे कल्भाश्च मे गोधूमाश्च मे मसुराश्च मे प्रियङ्गवश्च मे नवश्च मे श्यामाकाश्च मे नीवाराश्च मे अस्मा च मे मृत्तिका च मे गरयश्च मे पर्वताश्च मे सिकताश्च मे वनस्पतयश्च मे हिरण्यञ्च मे यश्च मे शीसञ्च मे त्रपुश्च मे श्यामञ्च मे लोहञ्च मे अग्निश्च मे आपश्च मे विरुदश्च मे ओषधयश्च मे कृष्णपत्यञ्च मे ग्राम्याश्च मे पशव आरण्याश्च यज्ञेन कल्पन्ता वित्तञ्च मे वित्तिश्च मे भूतञ्च मे भूतिश्च मे वसुस मे वसतिश्च मे कर्म च मे शक्तिश्च मे अर्धश्च मे एमश्च मे इतिश्च मे गतिश्च मे अग्निश्च म इन्दश्च मे सोमश्च म इन्दश्च मे सविता च म इन्दश्च मे सरस्वती च म इन्दश्च मे पूषा च म इन्दश्च मे बृहस्पतिश्च म इन्दश्च मे मित्रश्च म इन्दश्च मे वरुणश्च म इन्दश्च मे त्वष्टा च म इन्दश्च मे धाता च म इन्दश्च मे विष्णुश्च म इन्दश्च मे शिनौ च म इन्दश्च मे मरुतश्च म इन्दश्च मे विश्वे च मे देवा इन्दश्च मे पृथिवी च म इन्दश्च मे अन्तरिक्षं च म इन्दश्च मे द्यौश्च म इन्दश्च मे दिशश्च म इन्दश्च मे मूर्धा च म इन्दश्च मे प्रजापतिश्च म इन्दश्च मे अगुंसश्च मे रश्मिश्च मेधाभ्यश्च मेधिपतिश्च म पागुंसश्च मे अन्तर्यामश्च म ऐन्द्रवायवश्च मे मैत्रा वरुणश्च म आश्नश्च मे प्रतिप्रस्थानश्च मे शुक्रश्च मे मन्ती च म आग्रहणश्च मे वैश्वदेवश्च मे ध्रुवश्च मे वैश्वानरश्च ऋतुग्रहाश्च मे तिग्राह्याश्च म ऐन्द्राग्रश्च मे वैश्वदेवश्च मे मरुत्वतीयाश्च मे माहेन्द्रश्च म आदित्यश्च मे सावित्रश्च मे सारस्वतश्च मे पौष्णश्च मे पात्नीवतश्च मे हार्योजनश्च मे यद्मश्च मे बर्हिश्च मे वेदिश्च मे दिष्ण्याश्च मे सुतश्च मे सबसाश्च मे ग्रावाणश्च मे स्वरवश्च पूर्वाश्च मे दिशवणे च मे ध्रुवणकृतश्च मे वायुव्यानि च मे पोतवृश्च म आधवनीयश्च म आग्नेहेन्द्रञ्च मे हविर्दानञ्च मे गृहाश्च मे सदश्च मे पुरोडाशाश्च मे पशिताश्च मे वृतश्च मे सुगाकारश्च मे अग्निश्च मे घर्मश्च मे अर्कश्च मे सूर्यश्च मे प्राणश्च मे शमेधश्च मे पृथिवी च मे धितिश्च मे धितिश्च मे द्यौश्च मे शक्वरीरङ्कुलयोदिश्च मे यज्ञेन कल्पन्तामृक्ष मे साम च मे स्तोमश्च मे युजुश्च मे दीक्षा च मे तपश्च मृतञ्च मे व्रतञ्च मे होरात्रयोः दृष्ट्या बृहद्दतन्तरे च मे यज्ञेन कल्पेताम् गर्भाश्च मे वस्सा च मे त्रयविश्च मे त्रयवी च मे दित्यवाच्च मे दित्यौही च मे पञ्चविच्च मे पञ्चवी च मे त्रिवत्सच्च मे त्रिवत्सा च मे तुर्यवाच्च मे तुर्यौही च मे पष्टवाच्च मे पष्टौही च मे उक्षा च मे वसा च मे ऋषभश्च मे वेहश्च मे रड्वाञ्च मे धेनुश्च मे आयुर्यज्ञेन कल्पतां प्राणो यज्ञेन कल्पतामपानो यज्ञेन कल्पतां व्यानो
यज्ञेन कल्पतां चक्षुर्यज्ञेन कल्पतागश्रोत्रैर्यज्ञेन कल्पतां मनो यज्ञेन कल्पतां वाग्यज्ञेन कल्पताम् आत्मा यज्ञेन कल्पता यज्ञो यज्ञेन कल्पताम् एका च मे तस्सच्च मे पञ्च च मे सप्त च मे नव च मे एकादश च मे त्रयोदश च मे पञ्चदश च मे सप्तदश च मे नवदश च मे एकविंशतिश्च मे त्रयोविंशतिश्च मे पञ्चविंशतिश्च मे सप्तविंशतिश्च मे नवविंशतिश्च मे एकत्रिंशच्च मे त्रयस्त्रिंशच्च मे चतुर्दश मेष्टौ च मे द्वादश च मे षोडश च मे विंशतिश्च मे चतुर्विंशतिश्च मेष्टाविंशतिश्च मे द्वात्रिंशच्च मे षट्त्रिंशच्च मे चत्वारिंशच्च मे चतुश्चत्वारिंशच्च मेष्टाचत्वारिंशच्च मे वाजश्च प्रसवश्च पिजश्च कृतश्च शुवश्च मूर्धा च व्यस्नियश्चान्त्यायनश्चान्त्यश्च भुवनश्च भुवनश्चाधिपतिश्च इडा देवहुर्मनुर्यज्ञनिर्बृहस्पतिरुक्ता मधानि सुगुंसि सद्विश्वे देवास्सोक्तवाच पृथिवीमातर्माहि गुंसेर्मधुमनिष्ये मधुजनिष्ये मधु वक्ष्यामि मधु वदिष्यामि मधुमतीं देवेभ्यो वाचमुद्यासकं शुश्रूषेण्यां मनुष्येभ्यस्तं मा देवा अवन्तु शोभायै पितरोणु वदन्तु ॐ शान्तिः शान्तिः शान्तिः।